मम प्रियाः देशवासिनः नमस्कारः। वयं जानीमः अद्य मेजर ध्यानचन्दवर्यस्य जन्म जयन्ती वर्तते, तथा च अस्माकं देशः तस्य स्मृतौ एतत् राष्ट्रिय खेला दिवस रूपेण अपि आमानयति। अहं विचारयन् आसं यत् कदाचित् अस्मिन् काले मेजर ध्यानचन्दवर्यस्य आत्मा यत्रापि भवेत् अतितरां प्रसन्नताम् अनुभवन् स्यात्। यतो हि जगति भारतीय हॉकी क्रीडायाः डिण्डिम घोषस्य कार्यं ध्यानचन्द महोदयस्य हॉकी खेलया एव कृतम्। तथा च दशकचतुष्टयानन्तरं प्रायेण 41 वर्षानन्तरं भारतस्य युवानः सुताः पुत्र्यश्च हॉकी क्रीडायां पुनरेकवारं प्राणप्रवेशं कृतवन्तः। अथ च भवेन्नां बहूनां पदकानां प्राप्तिः, परं च यावदवधि हॉकी क्रीडायां पदकं नैव लभ्यते चेत् भारतस्य नैकोऽपि नागरिकः विजयस्य आनन्दम् अनुभवितुं नैव शक्नोति। अपि च अस्मिन् क्रमे ओलम्पिक क्रीडा महोत्सवे हॉकी पदकम् अवाप्तम्, दशकचतुष्टयानन्तरम् अवाप्तम्। भवन्तः कल्पयितुं शक्नुवन्ति, मेजर ध्यानचन्दवर्यस्य हृदि, तस्य आत्मनि सः यत्रापि भवेत् तत्र कियती प्रसन्नता सम्भविता। तथा च ध्यानचन्द महोदयस्य सम्पूर्णमपि जीवनं क्रीडायै समर्पितमासीत्। अतएव साम्प्रतं यदा देशस्य युवजनेषु अस्मदीयेषु पुत्रीपुत्रेषु क्रीडां प्रति यत् आकर्षणम् अवलोक्यते, पितरौ अपि बालाः यदि क्रीडासु अग्रेसरन्ति तदा प्रसन्नताम् अनुभवतः। एषा या उत्कण्ठा दृश्यते खलु, अवगच्छामि एषः एव मेजर ध्यानचन्दवर्यस्य कृते उत्तमोत्तमः श्रद्धाञ्जलिः अस्ति। यदापि क्रीडाविषये चर्चा भवति तदा स्वभावतः अस्मत्समक्षम् अखिलयुवसन्ततिः समागच्छति। यदा च वयं यूनः प्रति सावधानं वीक्षामहे तर्हि बहु परिवर्तनं दरीदृश्यते। यूनां मनः परिवर्तितम्। अद्यतनाः युवानः जर्जराणां कालबहिर्गतानां च रीतिपरम्पराणाम् अपेक्षया किमपि नवाचरणं विधातुम् इच्छन्ति, नवरीत्या कार्यं कर्तुम् इच्छन्ति। युवमनः पूर्वनिर्मितमार्गेषु गन्तुं नैव समीहते, अपि तु नूतनमार्गनिर्माणं योजयति। एतेन अज्ञातमार्गेषु पदसन्धारणं कल्प्यते। नूतनगन्तव्यं, नवलक्ष्यं, नवमार्गं, नवाकांक्षां च करोति। युवा यदा मनसि किमपि निर्धारयति तदा प्राणपणेन सन्नद्धः भवति, अहर्निशं परिश्रमं करोति। वयं पश्यामः यत् किञ्चित् कालपूर्वमेव भारतेन स्वीयम् अन्तरिक्षक्षेत्रं विवृतीकृतम्। युवजनैश्च सत्वरमेव तदवसरः अधिगृहीतः। अस्य लाभम् अवाप्तुं महाविद्यालयानां, विश्वविद्यालयानां, नैजक्षेत्राणां च युवजनाः सम्मुखम् आगताः। मम दृढविश्वासः यद् अनागते उपग्रहाणाम् अधिसंख्यम् अस्माकं युवभिः छात्रैः, महाविद्यालय, विश्वविद्यालय, प्रयोगशाला सम्बद्धैश्च अध्येतृभिः अभिकल्पितं भविष्यति। यत्र कुत्रापि वयं पश्यामः, कस्मिन्नपि परिवारे गच्छामः, कियान् अपि सम्पन्नः शिक्षितः वा परिवारः भवेत्, तत्रत्यैः युवजनैः सह यदा सम्भाषणं कुर्मः तदा असौ पारिवारिकपरम्पराभिः विचलनं प्रदर्शयति। स्टार्टअप करिष्यामि अथवा स्टार्टअप क्षेत्रे गमिष्यामि इति घोषयति। अस्य अर्थः यत् तस्य मनः संशयं स्वीकर्तुम् उत्सुकम्। अनेन एव अद्य लघुनगरेषु अपि स्टार्टअप संस्कृतेः विस्तारः जायते। एतस्मिन्नहम् उज्ज्वलभविष्यम् अवलोकयामि। कतिपयदिनपूर्वमेव अस्माकं देशे क्रीडनकानां चर्चा प्रावर्तत। यदा एषः विषयः अस्माकं यूनां मनसि समागतः तदा तैः अखिलसंसारे भारतीयक्रीडनकानाम् अभिज्ञानं स्थापयितुं सङ्कल्पितम्। साम्प्रतं नूतनप्रयोगाः विधीयन्ते। संसारे क्रीडनकानाम् आपणी बहु विस्तृता अस्ति। प्रायः 6-7 लक्षकोटिरूप्यकमितो व्यापारः भवति। साम्प्रतं तस्मिन् भारतस्य अंशः अतिसीमितः। परं कथं क्रीडनक निर्माणं भवेत्, क्रीडनकानां वैविध्यं कीदृशमस्तु,
क्रीडनकेषु कीदृशः प्रविधि भवतु, बालमनोविज्ञानानुरूपं क्रीडनकं कीदृशं स्यात् इत्यादिषु विषयेषु अस्माकं देशीयाः युवानः अवधानं कुर्वन्ति, योगदानं च कर्तुम् ईहन्ते। सखायः अन्यश्चैकः विचारः यः चित्तं मोदयति विश्वासं च दृढयति तद् भवद्भ्यः ज्ञापितं भवेत् यत् अस्माकं स्वभावः शिथिलः अस्थिरश्चावर्तत, तस्य स्थाने मम देशीयानां यूनां मनांसि साम्प्रतं सर्वश्रेष्ठं प्रति केन्द्रितानि सन्ति। असौ सर्वोत्तमं सर्वोत्कृष्टरीत्या च कर्तुम् इच्छति। एषः स्वभावः राष्ट्रस्य महती शक्तिरूपेण प्रतिष्ठितोऽस्ति। सखायः साम्प्रतं ओलम्पिकायोजनेन महत् प्रभावः उपपादितः। ओलम्पिकानन्तरं पैराओलम्पिक स्पर्धाः आयोज्यन्ते। एतासु क्रीडासु विश्वापेक्षया देशेन अल्पतरम् अधिगतं स्यात्, किन्तु विश्वासोत्पादनार्थं तु प्रभूतम् अधिगतम्। अद्य युवजनाः न केवलं क्रीडां प्रति अपितु तत्सम्बद्ध संभावनां प्रति अपि अवलोकयन्ति। असौ अस्य आमूल परिवेशं सूक्ष्मतया निरीक्षते, तस्य सामर्थ्यम् अवगच्छति, तेन च साकम् आत्मानं यथा कथमपि योजयितुम् इच्छति। साम्प्रतमसौ परम्परागत विषयापेक्षया नूतनं परिक्षेत्रम् अङ्गीकरोति। मम देशवासिनः यदा एतावद् आवेगः समुपस्थितः तदा प्रत्येकं परिवारे क्रीडा चर्चा जायते। भवन्तः कथयन्तु, अपि एषः आवेगः शमनीयः विरमणीयः वा? नैव, न कदापि। भवन्तोऽपि सम्भवतः ममानुरूपमेव चिन्तयन्ति यत् साम्प्रतं देशे क्रीडानां खेलानां खेलभावनायाश्च प्रसारः नैव रोधनीयः। एषः आवेगस्तु पारिवारिके सामाजिके राष्ट्रिये च जीवने स्थायी करणीयः। एषः भावः उत्साहेन सततं ऊर्जया च परिपूरणीयः। गृहमस्तु बहिर्वा ग्रामः नगरं वा अस्माकं क्रीडाक्षेत्राणि जनपूरितानि भवितव्यानि। सर्वे खेलन्तु खिलन्तु च। भवद्भिः स्मृतं भवेत् यद् मया रक्तदुर्गतः सर्वेषां प्रयासः इति विषये कथितमासीत्। सर्वेषां प्रयासैः एव भारतं क्रीडासु स्वीयम् अपेक्षितम् उन्नतत्वम् अधिगमिष्यति, यस्य असौ अधिकारी वर्तते। मेजर ध्यानचंद सदृशैः महानुभावैः यः मार्गः प्रदर्शितोऽस्ति तस्मिन् अग्रेसरणम् अस्माकं दायित्वमस्ति। वर्षाणाम् अनन्तरं देशे ईदृशः कालखण्डः समागतः यदा खेलाः प्रति परिवारे समाजे राज्ये राष्ट्रे च जनाः एकमनसा संयुक्ताः भवन्ति। मम प्रियाः युवानः, एतदवसरस्य सदुपयोगेन अस्माभिः विविधासु क्रीडासु कौशलम् अधिगन्तव्यम्। प्रतिग्रामं खेलस्पर्धाः सततम् आयोजनीयाः। स्पर्धाभिः एव खेलविस्तरः विकासश्च भवति, क्रीडकाः विकसन्ति। आगच्छन्तु वयं देशवासिनः स्वीय यथासम्भव योगदानेन एतत् खेलागतिम् अग्रे सारयाम। सबका प्रयास इति सम्भूय प्रयासः इति मन्त्रेण स्वप्नं साकारं करवाम। मम प्रियाः देशवासिनः, श्वः जन्माष्टमी महापर्व अपि अस्ति। जन्माष्टमी अर्थात् भगवतो योगेश्वरस्य श्रीकृष्णस्य जन्मोत्सवः। वयं भगवतः सर्वरूपैः परिचिताः स्मः। नटखट इति चञ्चलकनय्यातः विराट रूपधारकं कृष्णं यावत्, अपि च शास्त्रतः शस्त्रसामर्थ्यधारकं कृष्णं यावत्, कलां सौन्दर्यं माधुर्यं च यावत् कृष्णः सर्वत्रास्ति। अहमेतत् वर्णयामि यतो हि जन्माष्टमीतः कतिपयदिनपूर्वं मया एकः रुचिकरः अनुभवः प्रत्यक्षीकृतः, यस्य वर्णनार्थं मम मनः उत्सुकं वर्तते। भवद्भिः स्मृतं भवेत् यत् एतन्मासस्य 20तमे दिनाङ्के भगवतः सोमनाथस्य मन्दिरसम्बद्धानां निर्माणकार्याणां लोकार्पणं विहितमस्ति। सोमनाथ मन्दिरतः 3-4 किलोमीटर मितान्तराले एव भालका तीर्थमस्ति। अस्मिन् तीर्थे भगवता श्रीकृष्णेन पृथिव्यां स्वीयजीवनस्य अन्तिमक्षणाः यापिताः। अस्मिन् लोके स्वीयलीलानां समापनं तत्र विहितम् आसीत्।
सोमनाथ न्यासेन अस्मिन् क्षेत्रे विकासस्य अनेके उपक्रमाः प्रचाल्यन्ते। भाल्का तीर्थ क्षेत्रे सम्पाद्यमानानां विकास कार्याणां विषये चिन्तयन् मम दृष्टिः एकया सुन्दर कला पुस्तिकया आकृष्टा। एषा पुस्तिका केनापि मम आवासात् बहिः मम कृते न्यस्ता आसीत्। अस्यां भगवतः कृष्णस्य अनेक रूपाणां भव्य चित्राणि वर्तन्ते। मया यदा पुस्तिकायाः पृष्ठपरिवर्तनम् आरब्धं तदा मम जिज्ञासा अधिकतरा सञ्जाता। यदा मया अस्याः चित्राणि अवलोकितानि तदा तेषु लिखितसन्देशाः पठिताः, येन मम मनः तया साकं मेलनार्थम् उत्सुकम् अवर्तत। मम कार्यालयेन तया सम्पर्कः साधितः। अन्यस्मिन्नेव दिने असौ आमन्त्रिता। तानि चित्राणि श्रीकृष्णस्य विविधच्छवीः दृष्ट्वा मम जिज्ञासा भृशम् अभिवर्धिता। अस्यामेव जिज्ञासायां मम सम्पर्कः जदुराणीदासी महाभागया अभवत्। एषा अमेरिकादेशीया अस्ति। जन्म लालनं पालनं च अमेरिकायाम् एव अभवत्। असौ इस्कॉन सम्बद्धा अस्ति। हरे कृष्ण अभियानेन युक्ता अस्ति। भक्तिकलायाम् असौ अतीव निपुणा अस्ति। भवन्तः जानन्ति यत् 2 दिवसानन्तरमेव सेप्टेम्बर मासे प्रथमे दिने इस्कॉन संस्थापकस्य श्रील प्रभुपाद स्वामिनः 125मिता जयन्तिः भविता। अस्मिन्नेव सन्दर्भे जदुराणीदासी महाभागा भारते आगता अस्ति। मम समक्षं सर्वप्रथमं प्रश्नम् आसीत् यत् यस्याः जन्म अमेरिकादेशे अभवत्, या च भारतीय भावैः नितान्तम् अनभिज्ञा वर्तत, सा भगवतः कृष्णस्य एतावन्ती मोहकचित्राणि कथं कर्तुम् अर्हति। तया साकं मम विस्तृता चर्चा अभवत्, परम् अहं तस्य कञ्चिदेव अंशमत्र प्रस्तौमि। प्रधानमन्त्रीवर्यः: जदुराणी महोदये, हरे कृष्ण। अहं भक्तिकलायाः विषये किञ्चित् पठितवान्, परम् एतस्मिन् विषये अस्माकं श्रोतॄणां कृते इतोपि बोधयतु। एतदर्थं भवत्याः उत्साहः रुचिः च उत्कृष्टे स्तः। जदुराणी महोदया: तर्हि भक्तिकला अस्माकं सविधे भक्ति आर्ट इल्यूमिनेशन्स् इत्यत्र एकः लेखः अस्ति, यः बोधयति यत् एषा कला मनोनिर्मिता, काल्पनिकी वा नास्ति, अपितु प्राचीन वैदिक शास्त्राधृता अस्ति। यथा ब्रह्मसंहिता इति। वै ओंकाराय पतितं स्क्लिन्नं वृन्दावनस्य गोस्वामी स्वयं भगवतः ब्रह्मणः ईश्वरः परमः कृष्णः सच्चिदानंद विग्रहः सः वेणुं कथं धरति, कथं तस्य सर्वाणि इन्द्रियाणि अन्येभ्यः इन्द्रियेभ्यः कार्यं कुर्वन्ति। अथ च श्रीमद्भागवत महापुराणे बर्हापीडं नटवरवपुः कर्णयोः कर्णिकारम् इत्यादि सर्वं सः कर्णयोः कर्णिका पुष्पाणि धारयति। वृन्दावन भूमौ सर्वत्र चरणकमलयोः चिह्नानि अङ्कयति। गोसमूहाः तस्य महिमगानं कुर्वन्ति। तस्य वेणुः सर्वेषां भाग्यशालिनां प्राणिनां हृदयं मनः च आकर्षयति। तर्हि सर्वमपि प्राचीनेभ्यः वैदिकशास्त्रेभ्यः अस्ति। एतेषां शास्त्राणां शक्तयः पारलौकिकेभ्यः व्यक्तित्वेभ्यः आयान्ति। अथ च ये शुद्धाः प्रेमिणः एताः आनयन्ति। वस्तुतः कला एव तेषां शक्तिः। अतएव एषा परिवर्तनकारिणी कथ्यते। एषा मम शक्तिः नैव इति। प्रधानमन्त्रीवर्यः: जदुराणी महोदये, भवत्याः कृते मम पार्श्वे विविध प्रकारकाः प्रश्नाः सन्ति। प्रकारान्तरेण 66-नवदश शताब्दतः अथ च 67-नवदश शताब्दतः शारीरिकरूपेण भवती भारतेन सह सम्पृक्ता अस्ति। किं भवती कृपया मां बोधयिष्यति यत् भारतं भवत्याः कृते किमस्ति? जदुराणी महोदया: प्रधानमन्त्रीवर्य, भारतं मम सर्वस्वम् अस्ति। कतिपय दिनानि पूर्वम् अहं राष्ट्रपतिवर्यं वदन्ती आसं यत् भारतं प्रविधिप्रयोगे बहु अग्रे आगतम्। ट्विटर, इंस्टाग्राम, आईफोन, उन्नत भवनानि सर्वाः च प्रमुख सुविधाः समेत्य पश्चिमं सम्यक्तया अनुसरति। परम् अहं जानामि भारतस्य वैभवम् एतेषु नास्ति।
भारतस्य वैभवं यः वर्धयति सः अस्ति अत्र स्वीकृतावतारः स्वयं योगेश्वरः श्रीकृष्णः। अत्रत्याः सर्वेऽपि अवताराः भगवान् शिवः श्रीरामः च अत्र उद्भूतौ। सर्वाः पवित्रनद्यः अत्र, वैष्णवसम्प्रदायस्य सर्वाणि तीर्थानि चात्र सन्ति। अतः भारतं विशेषरूपेण च वृन्दावनं ब्रह्माण्डे महत्त्वपूर्णं स्थानमस्ति। वृन्दावनं सर्वेषां वैकुण्ठलोकानां स्रोतः, द्वारिकायाः स्रोतः, सर्वेषां भूतानाम् उत्पत्तिकारणम्। अतः अहं भारते स्निह्यामि। प्रधानमन्त्रीवर्यः: धन्यवादः जदुराणी महोदये। हरे कृष्ण। सखायः विश्वे लोकाः यदा अद्य भारतीय आध्यात्म विषये अथ च दर्शन विषये एतावत् विचारयन्ति तर्हि अस्माकमपि दायित्वं भवति यत् वयं स्वीयाः एताः महत्परम्पराः अग्रे नयेम। यः कालबाह्यः सः त्यक्तव्यः एव, परं यः कालातीतः सः अग्रे अपि नेतव्यः। वयं स्वपर्वाणि आचरेम, तेषां वैज्ञानिकताम् अवगच्छेम, तत्र निहितार्थं जानीयाम। न एतावत् एव, प्रत्येकं पर्वणि कश्चन सन्देशः भवति एव, कश्चन च संस्कारः भवति। अस्माभिः ज्ञातव्यं, जीवनीयम्, अथ च भावी सन्ततिभ्यः न्यासरूपेण वर्धनीयम् अपि। अहं पुनरेकवारं जन्माष्टमी पर्वणि सर्वेभ्यः देशवासिभ्यः जन्माष्टमी शुभकामनाः प्रकटयामि। मम प्रियाः देशवासिनः, एतस्मिन् कोरोना कालखण्डे स्वच्छताया विषये मया यावत् सम्भाषणीयम् आसीत् कदाचित् तावत् न सम्भाषितम्, उत तत्र न्यूनता जाता। अहमपि भावयामि यत् स्वच्छताभियानं लेशमात्रं न विस्मर्तव्यम्। राष्ट्रनिर्माणाय सर्वेषां प्रयासः कथं सर्वविकासं करोति, एतस्य उदाहरणानि अस्मान् प्रेरयन्ति। सहैव किमपि कर्तुं नवोर्जसा आपूरयन्ति, नवविश्वासं पूरयन्ति, अस्माकं संकल्पे प्राणवायोः सञ्चरणं कुर्वन्ति। एतद्वयं सम्यक् प्रकारेण जानीमः यत् यदा कदा स्वच्छ भारताभियानस्य विषयः आयाति तदा इन्दोरनगरस्य नाम आयाति एव। यतः इन्दोरनगरेण स्वच्छता सन्दर्भे स्वकीया विशेषच्छवि निर्मिता, अथ च इन्दोरनागरिकाः एतदर्थम् अभिनन्दनयोग्याः अपि। अस्माकम् एतत् इन्दोरनगरम् अनेकेभ्यः वर्षेभ्यः स्वच्छ भारत रैंकिंग इत्यस्मिन् प्रसङ्गे प्रथमस्थाने अस्ति। इदानीम् इन्दोरवासिनः स्वच्छ भारतस्य मानाङ्केन न सन्तुष्टा, ते अग्रेसरा भवितुम् अर्हन्ति, विशिष्टं किमपि कर्तुम् इच्छन्ति। अथ च तैः मनसि निर्णीतं यत् वाटर् प्लस् सिटी कर्तुं पूर्णमनोयोगेन निरताः स्याम। वाटर प्लस सिटी अर्थात एतादृशं नगरं यत्र संशोधनं विना दूषितं जलं कस्मिन्नपि सार्वजनिक जलस्रोतसि न प्रवहेत्। अत्रत्य नागरिकैः अग्रे आगत्य स्वीयाः नालिकाः सीवर लाइन इति मलनालिकाभिः संयोजिताः। स्वच्छताभियानम् अपि प्रवर्तितम्, अथ च एतेन कारणेन सरस्वत्यां कान्हनद्यां च प्रवाह्यमानं दूषितजलम् अत्यन्तं न्यूनं जातम्। परिणामतः परिष्कारः दृश्यते। अद्य यदा अस्माकं देशः स्वतन्त्रताया अमृत महोत्सवम् आचरति तदा अस्माभिः अवधातव्यं यत् स्वच्छ भारताभियानस्य संकल्पः अस्माभिः मन्दं कदापि नैव करणीयः। अस्माकं देशे यावन्ति अधिकानि नगराणि वाटर प्लस सिटी इति भविष्यन्ति तावती एव स्वच्छता एधिता। अस्मदीयाः नद्यः अपि स्वच्छा भविष्यन्ति, अथ च जलरक्षणस्य मानवीयं दायित्वमपि संस्कारान्वितं भविष्यति। सखायाः, मम पुरतः उदाहरणमेकं बिहारस्य मधुबनीतः अस्ति। मधुबन्यां डॉक्टर राजेंद्र प्रसाद कृषि विश्वविद्यालये तत्रत्येन स्थानीय कृषि विज्ञान केन्द्रेण च सम्मिल्य उत्तमः कश्चन प्रयत्नः विहितः। अस्य लाभः कृषकेभ्यः तु जायमानः एव वर्तते, स्वच्छ भारताभियानाय अपि नूतना शक्तिः अवाप्ता। विश्वविद्यालयस्य अस्य उपक्रमस्य नाम वर्तते सुकृषि प्रतिमानम्। सुकृषि प्रतिमानस्य लक्ष्यं वर्तते यत् ग्रामेभ्यः प्रदूषणस्य न्यूनीकरणम्। अस्य प्रतिमानस्य अन्तर्गतं ग्रामीणेभ्यः कृषकेभ्यः गोमयः, कृषिक्षेत्रेभ्यः गृहेभ्यः च अवकरः एकत्रीक्रियते। एतदाधारीकृत्य च तेभ्यः अनिलकोषाय धनं दीयते। यः अवकरः ग्रामेभ्यः एकत्रीक्रियते तन्निवारणाय कृमि उर्वरकस्य निर्माणमपि क्रियते। सुकृषि प्रतिमानस्य चत्वारः लाभाः तु प्रत्यक्षतया दृश्यन्ते। प्रथमस्तु ग्रामेभ्यः प्रदूषणात् मुक्ति, द्वितीयः ग्रामेभ्यः मालिन्यात् मुक्ति,
तृतीयः ग्रामीणेभ्यः अनिलकोशार्थं धनप्राप्तिः, चतुर्थश्च कृषकेभ्यः जैविकोर्वरकं भवन्तः चिन्तयन्तु। एतादृशाः प्रयत्नाः अस्माकं ग्रामाणां कियतीं शक्तिं वर्धयितुं शक्नुवन्ति। अयमेव आत्मनिर्भर विषयः वर्तते। अहम् एतस्य देशस्य प्रत्येकं पञ्चायतं कथयामि यत् एतादृशमेव किमपि कर्तुं ते अपि स्वस्मिन् स्थाने चिन्तयन्तु। सखायः, यदा वयं किमपि लक्ष्यम् अधिकृत्य अग्रे सरामः तर्हि निश्चयेन परिणामाः लभ्यन्ते एव। साम्प्रतं भवन्तः एव तमिल्नाडुराज्यस्य शिवगंगा जनपदस्य काञ्जीरङ्गाल पञ्चायतं पश्यन्तु। अनेन लघुना पञ्चायतेन किं कृतं? भवन्तः अवकरेभ्यः धनसम्पादन रूप प्रतिमानम् अत्र द्रक्ष्यन्ति। अत्र ग्रामीण पञ्चायतेन स्थानीयैः जनैः सह सम्मिल्य अवकरेभ्यः विद्युन्निर्माण सम्बद्धां स्थानीयाम् एकां परियोजनां स्वस्मिन् ग्रामे कृतवन्तः। सम्पूर्ण ग्रामेभ्यः अवकराः एकत्रीक्रियन्ते, तेभ्यः विद्युत् निर्मीयते, अवशिष्टा च उत्पादाः कीटनाशकरूपेण विक्रियन्ते अपि। प्रतिदिनं 2 टन मितस्य अवकरस्य निस्तारण क्षमता वर्तते। अस्य ग्रामस्य विद्युत् उत्पादन केन्द्रस्य अनेन निर्मीयमाणा विद्युत् ग्रामस्य मार्गीय प्रकाश व्यवस्थायै अन्यस्मै आवश्यकोपयोगाय च जायमाना वर्तते। अनेन पञ्चायतस्य धनं तु अवशिष्यते एव, तच्च धनं अन्यविध विकासकार्याय अपि प्रयुज्यते। इदानीं भवन्तः एव वदन्तु यत् तमिल्नाडु स्थितस्य शिवगंगा जनपदस्य लघुपञ्चायतः अस्मभ्यं सर्वेभ्यः देशवासिभ्यः प्रेरणाप्रदः वर्तते वा न वा? अद्भुतं साधितवन्तः खलु इमे। मम प्रियाः देशवासिनः, मन की बात प्रसारणं साम्प्रतं भारतस्य सीम्नि एव परिमितं नैव वर्तते। विश्वस्य विभिन्नेषु कोणेषु मन की बात इत्यस्मिन् सन्दर्भे चर्चा भवति। विदेशेषु निवासं कुर्वत्सु जनेषु ये भारतीयाः सन्ति तेऽपि मह्यं विनूतनाः सूचनाः प्रयच्छन्तः भवन्ति। विदेशेष्वपि ये अद्भुताः कार्यक्रमाः प्रचलन्ति तेषां विषये मन की बात इत्यनेन कार्यक्रममाध्यमेन भवद्भ्यः सूचना प्रदानं कदाचित् मह्यं रोचते। अद्यापि अहं कतिपयान् एतादृशान् जनान् परिचाययामि। भवद्भ्यः कञ्चित् ध्वनिं श्रावयामि, अवधानपुरस्सरं शृण्वन्तु। रेडियो यूनिटी 90 FM। नमो नमः सर्वेभ्यः। मम नाम गंगा। भवन्तः शृण्वन्तु रेडियो यूनिटी 90 FM, एक भारतं श्रेष्ठ भारतम्। अहम् एकतामूर्ते मार्गदर्शिका एवं रेडियो यूनिटी माध्यमे आर्जे अस्मि। अद्य संस्कृतदिनम् अस्ति। सर्वेभ्यः बहव्यः शुभकामनाः सन्तु। सरदार वल्लभभाई पटेल महोदयः लौहपुरुषः इत्युच्यते। 1320तमे वर्षे लौहसङ्ग्रहस्य अभियानम् आरब्धम्। 34,100 टन परिमितस्य लौहस्य गलनं कृतम्। झारखण्डस्य एकः कृषकः मुद्गरस्य दानं कृतवान्। भवन्तः शृण्वन्तु रेडियो यूनिटी 90 FM, एक भारतं श्रेष्ठ भारतम्। सखायः, भाषां तु भवन्तः अवगतवन्तः स्युः। आकाशवाण्याम् एषः संस्कृतेन वार्तालापः क्रियमाणः वर्तते। या च वार्तालापं कुर्वती अस्ति सा आर्जे गंगा। आर्जे गंगा गुजरातस्य रेडियो जोकीज इत्यस्य गणसदस्या वर्तते। तासां सख्यः वर्तन्ते आर्जे नीलम, आर्जे गुरुः, आर्जे हेतल इत्यादयः। एते सर्वे सम्मिल्य गुजराते केवडिया स्थाने साम्प्रतं संस्कृतभाषायाः सम्मानवर्धनाय सन्नद्धाः सन्ति। यत्र विश्वस्य सर्वाधिका उन्नता प्रतिमा अस्माकं देशस्य गौरवभूता एकतायाः प्रतिमा स्टैच्यू ऑफ यूनिटी विद्यते, तस्य केवडिया स्थानस्य विषये वदामि। एते सर्वे एतादृशाः रेडियो जॉकीज इति कार्यक्रम संचालकाः सन्ति, ये सहैव नैकविधाः भूमिकाः निर्वहन्ति। एते पर्यटक मार्गदर्शक रूपेण स्वीयां सेवां प्रयच्छन्ति। तेन सहैव कम्युनिटी रेडियो, इनिशिएटिव रेडियो, यूनिटी 90 FM रेडियो इत्यादिकं च सञ्चालयन्ति। एते आर्जे स्वीय श्रोतृभिः सह संस्कृतेन वार्तालापं कुर्वन्ति, तेभ्यः च संस्कृतमाध्यमेन सूचनाः प्रयच्छन्ति। सखायः, अस्माकं देशे संस्कृतविषये प्रोक्तमस्ति, अमृतं संस्कृतं मित्रं सरसं सरलं वचः एकता मूलकं राष्ट्रे ज्ञान विज्ञान पोषकम्। अर्थात अस्मदीया संस्कृत भाषा सरसापि सरलापि
संस्कृतं स्वीय विचाराणां निज साहित्यस्य च माध्यमेन ज्ञान विज्ञानयोः राष्ट्रस्य च एकतामपि पोषयति, एनां दृढतरां विदधाति। संस्कृत साहित्ये मानवतायाः ज्ञानस्य च एतादृगेव दिव्यदर्शनं वर्तते यद्धि कमपि आकर्षयितुम् अर्हति। नातिचिरमेव अहं बहूनां तादृशानां जनानां विषये ज्ञातवान् ये हि विदेशेषु संस्कृतपाठनस्य प्रेरकं कार्यं कुर्वन्ति। एतादृशः एव जनः अस्ति श्रीमान् रट्गर् कॉटन् हॉर्स्ट, यो हि आयर्लैंड देशे संस्कृतस्य विख्यातः विद्वान् शिक्षकश्च अस्ति। तत्रत्यान् बालान् च संस्कृतं पाठयति। अत्र अस्मदीये पूर्वस्मिन् दिग्विभागे भारत थाईलैंड देशो मध्ये च सांस्कृतिक सम्बन्धानां दृढीकरणे संस्कृतभाषायाः अपि महत्त्वाधायिनी भूमिका अस्ति। डॉक्टर चिरापट प्रपंड विद्या, डॉक्टर कुसुमा रक्षामणिः एतौ द्वावपि थाईलैंड देशे संस्कृतभाषायाः प्रचार प्रसारार्थम् अतितरां महत्त्वपूर्णां भूमिकां निभालयतः। एतौ थाई संस्कृतभाषयोः तुलनात्मक साहित्यस्य रचनामपि अकुरुताम्। एतादृशः एव प्राचार्यः अस्ति श्रीमान् बोरिस जाखरिन्। रशिया देशे मॉस्को शासकीय विश्वविद्यालये असौ संस्कृतं पाठयति। असौ अनेकानि शोधपत्राणि पुस्तकानि च प्रकाशितवान्। अमुना बहूनां संस्कृतपुस्तकानां रूसी भाषान्तरम् अपि कृतम्। एवमेव ऑस्ट्रेलिया देशस्य सिडनी संस्कृत विद्यालयः बहुषु प्रमुख संस्थानेषु अन्यतमः, यत्र विद्यार्थिभ्यः संस्कृतभाषा पाठ्यते। एते विद्यालयाः बालानां कृते संस्कृत व्याकरण शिबिराणि, संस्कृत नाटकानि, संस्कृत दिवस सदृशां च कार्यक्रमान् अपि आयोजयन्ति। सखायः सद्यः व्यतीतेषु दिनेषु ये प्रयासाः अनुष्ठिताः तेषां कारणात् संस्कृत विषयिणी नवीना जागर्तिः प्रतिष्ठते। कालोऽयं समागतः यद्वयम् अस्यां दिशि स्वीयान् प्रयासान् इतोपि संवर्धयाम। अस्मदीयदायस्य संरक्षणं, तस्य सम्भालनं, नवीन सन्ततये च प्रदानम् एतदस्माकं सर्वेषां कर्तव्यं वर्तते, अथ च भावी वंशानामेषु अधिकारोऽपि अस्ति। अधुना कालोऽस्ति एतेषां कार्याणां कृतेपि सर्वेषां प्रयासाः आधिक्येन विवर्धेरन्। सखायः यदि भवन्तः एतादृक् प्रयासेषु संलग्नं कमपि जनं जानन्ति, एतादृशी काचिदपि सूचना भवतां पार्श्वे अस्ति चेत् कृपया #सेलिब्रेटिंग संस्कृत इति पुटेन साकं सामाजिक संचार माध्यमेषु तत्सम्बद्धां सूचनाम् अवश्यमेव संविभाजयन्तु। मम प्रियाः देशवासिनः, आगामिषु कतिपयेषु एव दिनेषु विश्वकर्मा जयन्ती अपि आगमिष्यति। अस्मदीय चिन्तनेषु भगवान् विश्वकर्मा विश्वस्य सृजनशक्तेः प्रतीकत्वेन आमान्यते। योऽपि स्वीय कौशलेन कस्यचिदपि वस्तुनः निर्माणं करोति, सृजति, भवतु तत् सीवनं वा सूचिकर्म, अस्तु वा तन्त्रांशः वा उपग्रहः, एतत् सर्वं भगवतः विश्वकर्मणः प्रकटीकरणम् अस्ति। जगति भवतु नाम कौशलस्य अभिज्ञानं साम्प्रतं नवीन पद्धत्या, किंच अस्मदीया ऋषयस्तु सहस्रशो वर्षेभ्यः कौशलं प्रमाणं च सबलं ख्यापितवन्तः। ते कौशलं कलाप्रावीण्यं दाक्षिण्यं च आस्थया योजयित्वा एतानि अस्माकं जीवनदर्शनस्य अंगत्वेन प्रतिष्ठापितवन्तः। अस्माकं वेदाः अपि अनेकानि सूक्तानि भगवते विश्वकर्मणे समर्पितवन्तः। सृष्टेः यावत्यः अपि बृहत्यः रचनाः सन्ति, यान्यपि नूतनानि बृहन्ति च कार्याणि जातानि, अस्मदीयेषु शास्त्रेषु तेषां श्रेयः भगवते विश्वकर्मणे एव समर्पितोऽस्ति। एतत्तु एकतः अस्य वृत्तस्य प्रतीकं वर्तते यत् संसारे यः कश्चन अपि विकासः नवाचारः वा भवति, सः कौशलमाध्यमेन एव भवति। भगवतः विश्वकर्मणः जयन्त्याः तस्य च पूजायाः पृष्ठभूमौ अयमेव भावः प्रवर्तते। अस्माकं शास्त्रेषु इदमपि प्रोक्तं, विश्वस्य कृते यस्य कर्म व्यापारः स विश्वकर्मा, अर्थात यः सृष्ट्या निर्माणेन च संबद्धानि सर्वाणि कार्याणि करोति सः विश्वकर्मा अस्ति। अस्माकं शास्त्रानुसारेण अस्मान् परितः निर्माण सृजनयोः संलग्नाः यावन्तोऽपि कौशलवन्तः कलाप्रवीणाः सन्ति, ते भगवतः विश्वकर्मणः रिक्तरूपाः सन्ति। एतेषाम् अभावे वयं निज जीवनं कल्पयितुम् अपि नैव शक्नुमः।
भवन्तः विचारयन्तु, भवतां गृहे विद्युत् प्रबन्धने किञ्चित् काठिन्यं भवेत्, तदवसरे भवतः विद्युत्कारः सुलभः नास्ति चेत् किं भविता? भवतां समक्षं कियती बृहती परिदेवना समापतिता। अस्मदीयं जीवनम् एतादृशैः बहुभिः कौशलपूर्णैः जनैः प्रचलति। भवन्तः भवतः परितः अवलोकयन्तु। भवन्तु नाम ते लौहकर्मिणः वा मृद्भाण्ड निर्मातारः, सन्तु काष्ठ सामग्री निर्मातारो वा विद्युत्काराः, ते गृहाणां वार्णिका वा स्वच्छताकर्मिणो वा जंगम दूरभाष लैपटॉप संगणक परिष्कारकाः वा भवेयुः। एते सर्वेपि सखायः निजकौशलकारणेन एव अभिज्ञायन्ते। आधुनिक स्वरूपे एतेपि विश्वकर्माणः एव वर्तन्ते, परं च सखायः अस्य अपरोपि पक्षः अस्ति, सः कदाचित् चिन्ताकारकोऽपि भवति। यस्मिन् देशे यत्रत्यायां संस्कृतौ परम्परासु विचारेषु च कौशलं दक्ष जनशक्तियुताश्च भगवता विश्वकर्मणा संयोजिताः स्युः, तत्र स्थितयः कथं परिवर्तिताः। एतस्मिन् काले अस्मदीये पारिवारिक जीवने, सामाजिक जीवने, राष्ट्र जीवने च कौशलस्य महान् प्रभावः भवति स्म, परं च दासताया सुदीर्घे कालखण्डे कौशलाय एतादृक् सम्मान प्रदात्री भावना शनैः शनैः विस्मृता जाता। विचार सरणी किंचित् तादृशी संजाता यत् कौशलाधृतानि कार्याणि लघूनि वा क्षुद्राणि इति परिभावयितुम् आरब्धम्। साम्प्रतं पश्यन्तु, अशेष विश्वं सर्वाधिकं बलं कौशलार्थमेव प्रयच्छति। भगवतः विश्वकर्मणः पूजापि केवलम् औपचारिकताभिरेव नैव पूर्णा। अस्माभिः कौशलं नूनं सम्माननीयं, कौशलं च अधिगन्तुम् अवश्यमेव श्रमः आचरणीयः। कौशलावाप्तिः नूनं गर्वविषयिणी भवेत्। यदापि वयं किमपि किञ्चिदपि नवीनम् आचरेम, ईषत् नवाचारं करवाम, किञ्चित् एतादृक् सर्जनं करवाम येन समाजस्य हितं भवेत्, जनजीवनं सरलं स्यात्, तदा अस्मदीया विश्वकर्मणः पूजा सार्थकी भविता। अद्य जगति दक्षजनानां कृते अवसराणां न्यूनता नास्ति। प्रगते बहवः पन्थानः सम्प्रति कौशलेन सन्नद्धाः भवन्ति। तर्हि आगच्छन्तु, अस्मिन् क्रमे वयं भगवतः विश्वकर्मणः पूजावसरे आस्थया सहैव तस्य सन्देशमपि स्वीकर्तुं सङ्कल्पयाम। अस्माकं पूजाया भावः अयमेव स्यात् यद् वयं कौशलस्य महत्त्वम् अवगमिष्यामः, तथा च कौशलयुतान्, भवतु नाम तेषां किमपि कार्यं, तान् पूर्णतया सम्मानयिष्यामः। मम प्रियाः देशवासिनः, कालोऽयमस्ति स्वाधीनताया 75तमवर्षस्य। वर्षेऽस्मिन् तु अस्माभिः प्रतिदिनं नवं सङ्कल्पनीयं, किमपि नूतनं विचारणीयं, तथा च किमपि अभिनवं कर्तुं स्वीयाकाङ्क्षा विवर्धनीया। अस्मदीयं भारतं यदा स्वाधीनताया 100 वर्षाणि पूर्णतां नेष्यति, तदा अस्मदीयाः इमे सङ्कल्पाः एव अस्य सफलतायाः निधाने दृष्टिपथम् आगमिष्यन्ति। अतएव नावसरोऽयम् अस्माभिः विलोपनीयः। अस्माभिः एतदर्थम् अधिकाधिकं स्वीयं योगदानं करणीयं, तथा च एतेषु अनुष्ठीयमानेषु प्रयासेषु अस्माभिः अपरमेकं तथ्यं सुस्मरणीयम्, औषधमपि अनुशासनमपि। देशे साम्प्रतं यावत् 62 कोटितोपि अधिका सूच्यौषधि मात्रा प्रदत्ता, किंच एवं सत्यपि अस्माभिः सुबहु अवधानं संधारणीयं, सतर्कता च अनुपालनीया अस्ति। अपि च नूनं सर्वदानुरूपं यदापि भवान् किमपि नूतनं कुर्यात्, नवीनं विचारयेद्वा, तदा तत्र मामपि नूनं समावेशयतु। भवतां पत्राणि सन्देशाञ्च प्रतीक्षिष्ये। अनया कामनया साकं भवतां सर्वेषां कृते आगम्यमानानां पर्वणां सन्दर्भे पुनरप्येकवारं भूयांसि वर्धापनानि। कोटिशो धन्यवादाः। नमस्कारः।